अथ द्वितीयोऽध्यायः। श्रीशुक उवाच गोविन्दभुजगुप्तायां द्वारवत्यां कुरुद्वः अवात्सिन्नारदो भीक्ष्णं कृष्णोपासनलालसः को नु राजन्निन्द्रियवान् मुकुन्दचरणाम्बुजं न भजेत् सर्वतो मृत्युरुपास्य ममरोत्तमैः तमेकदा तु देवर्षिं वसुदेवो गृहागतम् अर्चितं सुखमासीनमभिवाद्येदमब्रवीत्। वसुदेव उवाच भगवन् भवतो यात्रा स्वस्तये सर्वदेहिनां कृपणानां यथा पित्रोरुत्तमश्लोकवर्त्मनां भूतानां देवचरितं दुःखाय च सुखाय च सुखायैव हि साधूनां त्वादृशामच्युतात्मनां भजन्ति ये यथा देवान् देवा अपि तथैव तान् छायेव कर्म सचिवाः साधवो दीनवत्सलाः ब्रह्मंस्तथापि पृच्छामो धर्मान् भागवतांस्तव यान् श्रुत्वा श्रद्धया मर्त्यो मुच्यते सर्वतो भयात्। अहं किल पुरानन्तं प्रजार्थो भुवि मुक्तिदम् अपूजयं न मोक्षाय मोहितो देवमायया यथा विचित्रव्यसनाद् भवद्भिर्विश्वतो भयात् मुच्ये मह्यञ्जसैवाद्धा तथा नश्याधिसुव्रत। श्रीशुक उवाच राजन्नेवं कृतप्रश्नो वसुदेवेन धीमता प्रीतस्तमाह देवर्षिर्हरेः संस्मारितो गुणैः। नारद उवाच सम्यगेतद्व्यवसितं भवता सात्वतर्षभ यत्पृच्छसे भागवतान् धर्मांस्त्वं विश्वभावनान् श्रुतोऽनुपठितोऽध्यात आदृतो वानुमोदितः सद्यः पुनाति सद्धर्मो देव विश्वद्रुहोऽपि हि त्वया परमकल्याणः पुण्यश्रवणकीर्तनः स्मारितो भगवानद्य देवो नारायणो मम अत्राप्युदाहरन्तीममितिहासं पुरातनम् आर्षभाणां च संवादं विदेहस्य महात्मनः प्रियव्रतो नाम सुतो मनोः स्वायम्भुवस्य यः तस्याग्निध्रस्ततो नाभिर्वृषभस्तत्सुतः स्मृतः तमाहुर्वासुदेवांशं मोक्षधर्मविवक्षया अवतीर्णं सुतशतं तस्यासीद् ब्रह्मपारगम्। तेषां वै भरतो ज्येष्ठो नारायणपरायणः विख्यातं वर्षमेतद्यन्नाम्ना भारतमद्भुतम् स भुक्तभोगां त्यक्त्वेमां निर्गतस्तपसा हरिम् उपासीनस्तत्पदवीं लेभे वैजन्मभिस्त्रिभिः तेषां नवनवद्वीपपतयोस्य समन्ततः कर्मतन्त्रप्रणेतार एकाशीतिर्द्विजातयः नवा भवन्महाभागा मुनयो ह्यर्थसंशिनः श्रमणा वातरशना आत्मविद्याविशारदाः कविर्हरिरन्तरिक्षः प्रबुद्धः पिप्पलायनः आविर्होत्रोऽथ द्रुमिलश्चमसः करभाजनः त एते भगवद्रूपं विश्वं सदसदात्मकम् आत्मनो व्यतिरेकेण पश्यन्तो व्यचरन्महीम् अव्याहतेष्टगतयः सुरसिद्धसाध्य गन्धर्वयक्षनरकिन्नरनागलोकान् मुक्ताश्चरन्ति मुनिचारणभूतनाथ विद्याधर द्विजगवां भुवनानि कामम् त एकदा निमेःसत्रमुपजग्मुर्यदृच्छया वितायमानं ऋषिभिरजनाभे महात्मनः तान् दृष्ट्वा सूर्यसङ्काशान् महाभागवतान् नृपः यजमानोऽग्नयो विप्राः सर्व एवोपतस्थिरे विदेहस्तानभिप्रेत्य नारायणपरायणान् प्रीतः सम्पूजयाञ्चक्रे आसनस्थान् यथार्हतः तान् रोचमानान् स्वरुचा ब्रह्मपुत्रोपमान्नव पप्रच्छ परमप्रीतः प्रश्रयावनतो नृपः। विदेह उवाच मन्ये भगवतः साक्षात् पार्षदान्वो मधुद्विषः विष्णोर्भूतानि लोकानां पावनाय चरन्ति हि दुर्लभो मानुषो देहो देहिनां क्षणभङ्गुरः तत्रापि दुर्लभं मन्ये वैकुण्ठप्रियदर्शनम् अत आत्यन्तिकं क्षेमं पृच्छामो भवतो नघाः संसारेऽस्मिन् क्षणार्धोऽपि सत्सङ्गस्येवधिर्नृणां धर्मान् भागवतान् ब्रूत यदि नः श्रुतये क्षमम् यैः प्रसन्नः प्रपन्नाय दास्यत्यात्मानमप्यजः। श्रीनारद उवाच
एवं ते निमिना पृष्टा वसुदेवमहत्तमाः प्रतिपूज्या ब्रुवन् प्रीत्या ससदस्यर्त्विजं नृपम्। कविरुवाच मन्ये कुतश्चिद् भयमच्युतस्य पादाम्बुजोपासनमत्र नित्यम्। उद्विग्नबुद्धेरसदात्मभावाद् विश्वात्मना यत्र निवर्तते भीः। ये वै भगवता प्रोक्ता उपाया ह्यात्मलब्धये अंजः पुंसामविदुषां विद्धि भागवतान् हितान्। यानास्थाय नरो राजन्न प्रमाद्येत कर्हिचित् धावन्निमील्य वा नेत्रे न स्खलेन्न पतेदिह। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वानुसृतस्वभावात् करोति यद्यत् सकलं परस्मै नारायणायेति समर्पयेत्तत्। भयं द्वितीयाभिनिवेशतस्यादीशादपेतस्य विपर्ययो स्मृतिः। तन्माययातो बुध आभजेत्तं भक्त्यैकयेशं गुरुदेवतात्मा। अविद्यमानोऽप्यवभाति हि द्वयोर्ध्यातुर्धिया स्वप्नमनोरथौ यथा। तत्कर्मसङ्कल्पविकल्पकं मनो बुधो निरुन्ध्यादभयं ततः स्यात्। शृण्वन् सुभद्राणि रथाङ्गपाणेर्जन्मानि कर्माणि च यानि लोके। गीतानि नामानि तदर्थकानि गायन् विलज्जो विचरेदसङ्गः। एवं व्रतस्वप्रियनामकीर्त्या जातानुरागो द्रुतचित्त उच्चैः। हसत्यथो रोदिति रौति गायत्युन्मादवन्नृत्यति लोकबाह्यः। खं वायुमग्निं सलिलं महिं च ज्योतिंषि सत्त्वानि दिशो द्रुमादीन्। सरित्समुद्रांश्च हरेः शरीरं यत्किञ्च भूतं प्रणमेदनन्यः। भक्तिः परेशानुभवो विरक्तिरन्यत्र चैषत्रिक एककालः। प्रपद्यमानस्य यथाश्नतस्युस्तुष्टिः पुष्टिः क्षुदपायोऽनुघासम्। इत्यच्युताङ्घ्रिं भजतोऽनुवृत्त्या भक्तिर्विरक्तिर्भगवत्प्रबोधः। भवन्ति वै भागवतस्य राजंस्ततः परां शान्तिमुपैति साक्षात्। राजोवाच अथ भागवतं ब्रूत यद्धर्मो यादृशो नृणां यथाचरति यद्ब्रूते यैर्लिङ्गैर्भगवत्प्रियः। हरिरुवाच सर्वभूतेषु यः पश्येद् भगवद्भावमात्मनः भूतानि भगवत्यात्मन्येष भागवतोत्तमः। ईश्वरे तदधीनेषु बालिशेषु द्विषत्सु च प्रेम मैत्रीकृपोपेक्षा यः करोति समध्यमः। अर्चायामेव हरये पूजां यः श्रद्धये हते न तद्भक्तेषु चान्येषु स भक्तः प्राकृतस्मृतः। गृहीत्वापीन्द्रियैरर्थान् यो न द्वेष्टि न हृष्यति विष्णोर्मायामिदं पश्यन् स वै भागवतोत्तमः। देहेन्द्रियप्राणमनोधियां यो जन्माप्ययक्षुद्भयतर्षकृच्छ्रैः संसारधर्मैरविमुह्यमानः स्मृत्या हरेर्भागवतप्रधानः। न कामकर्मबीजानां यस्य चेतसि सम्भवः वासुदेवैकनिलयः स वै भागवतोत्तमः। न यस्य जन्म कर्मभ्यां न वर्णाश्रमजातिभिः सज्जतेऽस्मिन्नहं भावो देहे वै स हरेः प्रियः। न यस्य स्वः पर इति वित्तेष्वात्मनिवाभिधा सर्वभूतसमशान्तः स वै भागवतोत्तमः। त्रिभुवनविभवहेतवेऽप्यकुण्ठस्मृतिरजितात्मसुरादिभिर्विमृग्यात् न चलति भगवत्पदारविन्दाल्लवनिमिषार्धमपि यः स वैष्णवाग्र्यः। भगवतौरुविक्रमाङ्घ्रिशाखा नखमणिचन्द्रिकया निरस्ततापे हृदि कथमुपसीदतां पुनः स प्रभवति चन्द्र इवोदितेर्कतापः। विसृजति हृदयं न यस्य साक्षाद्धरिरवशाभिहितोऽप्यघौघनाशः। प्रणयरशनया धृताङ्घ्रिपद्मः स भवति भागवतप्रधान उक्तः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 2योऽध्यायः।